साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। शरीरं स्वरूपं तथा वा कलत्रं शरीरं स्वरूपं तथा वा कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेनालग्नं गुरुरङ्गिरिपदमे तथा किं तथा किं कलत्रं धनं पुत्रपौत्रादि सर्वं कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बन्धव सर्वं मताधिजातं मनश्चेनालग्नं गुरुरङ्गिरिपदमे तथा किं तथा किं तथा किं तथा किं षडङ्गादि वेदमुखे शास्त्र विद्या षडङ्गादि वेदमुखे शास्त्र विद्या कवित्यादि गदं सुपादं करोति मनश्चेनालग्नं गुरुरङ्गिरिपदमे तथा किं तथा किं तथा किं तथा किं विदेशेषु मान्यं स्वदेशेषु धन्यं विदेशेषु मान्यं स्वदेशेषु धन्यं सदाचारुवृत्तेषु मथो न चान्यं मनश्चेनालग्नं गुरुरङ्गिरिपदमे तथा किं तथा किं तथा किं तथा किं श्याममण्डले भूपलवृन्दे श्याममण्डले भूपलवृन्दे सदा सेवितं यशपादरविन्दं मनश्चेनालग्नं गुरुरङ्गिरिपदमे तथा किं तथा किं तथा किं तथा किं यशो मे गतं भिक्षु दानप्रताप यशो मे गतं भिक्षु दानप्रताप
मनश्चेन लग्नं गुरुरङ्घ्रिपद्मे तथा किं तथा किं तथा किं तथा किम् न भोगेन योगेन भावाजिराजो न भोगेन योगेन भावाजिराजो न कान्ता सुखेनैव वित्तेषु चित्तं मनश्चेन लग्नं गुरुरङ्घ्रिपद्मे तथा किं तथा किं तथा किं तथा किम् अनर्ज्ञानि रत्नानि भुक्तानि सम्यक् अनर्ज्ञानि रत्नानि भुक्तानि सम्यक् समलिङ्गिता कामिनी यामिनीषु मनश्चेन लग्नं गुरुरङ्घ्रिपद्मे तथा किं तथा किं तथा किं तथा किम् गुरुरष्टकं यः पठेत् पुण्यादेहि यतिर्भूपति ब्रह्मचारी च देहि लभेत् वञ्चितार्थ पदं ब्रह्मा